आदौ चतुर्षु धामसु विराजमानस्य तस्य परमपुरुषस्य अर्चास्वरूपस्य परिपूर्णरूपेण अनुसन्धानं विधाय इदानीं ग्रन्थम् आरभते। आदावेव सविशेषाद्वैतसिद्धान्तस्य तत्त्वं संगृह्य उपपादयति। तत्र मुख्यं तत्त्वं सः श्रीमन्नारायणः। स कीदृशः? अद्वैतस्वरूपः। अद्वैतं केवलं निर्विशेषम् अद्वैतं न, प्रत्युत सविशेषम् अद्वैतम्। तदर्थमेव वक्ति चिदचिद्विशिष्टम् अद्वैतं तत्त्वम्। चिदा अचिदा च विशिष्टं तत् नारायण तत्त्वम्। सः एकाकी ब्रह्मचारी सर्वथा विशेषणादिभ्यः शून्यः न, चिदा अचिदा च विशिष्टः। जगतीतले तु विद्यमानं तु तत्त्वं त्रयं, चित्तत्वम् अचित्तत्वम् ईश्वरतत्त्वम्। तस्यैव पुनः विस्तारः पञ्चधा, तस्यैव पुनः विस्तारः द्वादशधा, तस्यैव पुनः विस्तारः चतुर्विंशतिधा इत्येवं रूपेण तु उपपादयितुं शक्यते। विद्यमानं तु तत्त्वं तु तत् एकं चिदचित् विशिष्टम्। तदेकं तत्त्वम् ईश्वरतत्त्वं चिदचिद्भ्यां विशिष्टम्। तर्हि चिदचिदोः विशेषणत्वम्, ईश्वरस्य तु विशेष्यत्वम्। विशेषणाभ्याम् एताभ्यां द्वाभ्यां विशिष्टं च तत् ईश्वरतत्त्वम् एकम् इत्यर्थः। तत्तत्त्वमेव श्रीमन्नारायणतत्त्वम्। शब्दः अन्यः योऽपि कोऽपि वा भवितुमर्हति, विद्यमानं तु तत्त्वं तत् चिदचिद्भ्यां विशिष्टम् एकं तत्त्वम्। अतः विशिष्टमद्वैतम्, विशिष्टयोः अद्वैतं विशिष्टाद्वैतम्। चित् अचित् एतद्वयमपि विशेषणं। चित् शब्देन जीवः उच्यते, अचित् शब्देन अचेतनः जडपदार्थः उच्यते, प्रकृतिरुच्यते। परिपूर्णरूपेण प्रपञ्चे व्याप्ता विस्तृता प्रकृतिः, तत्र च अयं जीवः अपि। जीवात्मानः अपि अनेके, गणना कर्तुं न शक्यते। तेऽपि अनादिनः, अनादयः। जीवाः अपि अनादयः, नित्याः। प्रकृतिरपि अनादिः, नित्या। परमपुरुषः अपि नित्यः, ईश्वरः। अतः ईश्वरः एताभ्यां द्वाभ्यां सर्वदा विशिष्टः एव। अस्य ईश्वरस्य संकोचविकासादिकं प्रपञ्चरूपेण विकासः, पुनः कारणरूपेण संकोचः। एतयोः द्वयोः द्वारा भवति, चिदचिदोः द्वारा।
जीवस्यापि ज्ञानेन विकासः। प्रकृतेस्तु विकासः घटपटादीनाम् अवयवविशिष्टानाम् अवयविरूपेण विकासः, भवनादिरूपेण, नगरादिरूपेण, देशादिरूपेण, सरित्समुद्रादिरूपेण। एवं सः एकः परमपुरुषः चिदचिद्विशिष्टः कारणरूपेण विशिष्टः कार्यरूपेण यदा विस्तारम् अवाप्नोति तदानीमपि एष एव ईश्वरः चिदचिद्भ्यां विशिष्टः एव विस्तारम् आप्नोति। अतः विस्तारः कस्य इति चेत् परमपुरुषस्य, विशेषणद्वारा विस्तारः। अतः मुख्यत्वं परमपुरुषस्यैव। तादृशः अयं परमपुरुषः श्रीमन्नारायणः कारणावस्थायां वा भवेत्, कार्यावस्थायां वा भवेत्, प्रपञ्चावस्थायां वा भवेत्, प्रपञ्चस्य लयावस्थायां वा भवेत्, सर्वत्रापि सः चिदचिद्विशिष्टः अद्वैतस्वरूपः एकः सः श्रीमन्नारायणः। तदेव तत्त्वम्। एतादृशः श्रीमन्नारायणः एव अस्माभिः सर्वैः अपि प्राप्यः। नाम जीवैः अस्माभिः इत्यर्थः। कैः? तच्छरीरभूतैः इत्यर्थः। यद्यपि वयं जीवाः तत्सम्बन्धं विहाय न स्मः, ज्ञानस्य प्रमुषितत्वात् कर्मसम्बन्धेन तं विस्मरामः। तदीयः अनादिः नित्यः कश्चन सम्बन्धः विस्मृतः भवति। अस्मिन् कर्मप्रपञ्चे लीनो भवति, सुखदुःखादिकम् अनुभुक्ते। नित्यसुखं तत्र परमपुरुषस्य प्राप्त्या एव। अतः एतादृश नित्यसुखकामनया प्राप्यः सः परमपुरुषः एव। नित्यसुखादिप्राप्तिः प्रपञ्चसङ्गमेन नास्ति, प्रपञ्चसम्बन्धेन नास्ति। यतोहि कर्म प्रवाह प्रग्रथितः अयं प्रपञ्चः। जीवः अपि एतादृशः एव। स्वर्गादिप्राप्त्या अपि नित्यसुखप्राप्तिः न भवति, तदपि सुखम् अनित्यमेव। क्षीणे पुण्ये मर्त्यलोकं विशन्ति। अतः प्राप्यः सः परमपुरुषः एव। प्राप्यः सः जीवः प्राप्ता। तर्हि कथम् अवाप्नोति तम्? यद्यपि तत् शरीररूपेणैव वर्तते, कारणावस्थायां कार्यावस्थायां च। प्रमुषितं तत् ज्ञानं परमपुरुषस्य अहं दासः तच्छरीरभूतः तदीयः तमेव अवाप्नोमि चेदेव मत्कृते नित्यं सुखम् इत्याकारकं परिज्ञानं भवेत् खलु एतस्य जीवस्य कृते। तदिदानीं प्रमुषितं। तदवाप्तिः परमपुरुषस्य शरणागत्या एव भवति, नान्यः कोऽपि मार्गः। तत्प्रपत्तिः तादृशस्य परमपुरुषस्य प्राप्यस्य शरणागतिः एव उपायः। नाम स एव उपायः, अन्यः उपायोऽपि नास्ति। प्राप्योऽपि स एव, उपायोऽपि स एव। परन्तु सः परमपुरुषः उपायः कदा भवति?
कदाच एनं स्वीकरोति, कदाच एतस्मै जीवाय नित्यसुखं प्रदातुं सिद्धो भवति इति चेत् यदा च अयं प्रसन्नः तदा प्रसादः सर्वदुःखानां, यदा प्रसादः भवति तदानीं सर्वदुःखानां हानिः। यदा च परमपुरुषः प्रसन्नो भवति तदानीं शरणागतं येनं प्रपन्नं जीवम् अङ्गीकरोति। अतः परमपुरुषस्य मुखविलासः, प्रसादः, प्रसन्नता अनिवार्या। किं करोति चेत् एषः जीवः सः परमपुरुषः प्रसन्नो भवति? भगवत् प्रसाद उपायः अपेक्षितः। तादृश भगवत् प्रसाद उपायः एव भक्तिः। भगवत् प्रसाद उपायः एव प्रपत्तिः। न कर्म न ज्ञानं, कर्मणा सह प्रसन्नो न भवति। कर्मणा कृतेन एषः जीवः एतस्मिन् विद्यमानादीनां च पापादीनां विनाशः भवति। अविद्यया मृत्युं तीर्त्वा क्रियमाणेन नित्यनैमित्तिक प्रायश्चित्तादि कर्मणा एतस्य मृत्युतरणं भवति, पापविमोकः भवति। ज्ञानेन अनेन उपासनेन परमपुरुषस्य सतत अनुसन्धानं भवति। केवलेन ज्ञानेन सह परमपुरुषः सन्तुष्टः न भवति, प्रसन्नः न भवति। तज्ज्ञानं यदा च भक्तिरूपापन्नं भवति तदानीं च प्रसन्नो भवति। अतः भक्त्या नाम भक्तिरूपापन्नेन ज्ञानेन, भक्तिरपि ज्ञानमेव खलु। तैलधारावदविच्छिन्न स्मृति संतति, सतत भगवदनुसन्धान। तिष्ठन् गच्छन् धावन् श्वसन् उन्मिषन् निमिषन् सर्वदा परमपुरुषस्य तस्य पूर्णपुरुषोत्तमस्य अनुसन्धानं, हरिध्यानं, केशवस्मरणं परम् इत्याद्युक्तरीत्या सतत भगवदनुसन्धानरूपमेव खलु तत् भक्ति इत्याकारकं, भक्तिरित्याकारकम्। अतः तादृश भक्त्या भक्तिरूपापन्नेन ज्ञानेन परमपुरुषः प्रसन्नो भवति। न केवलया भक्त्या अपि, भक्तिः शरणागतिपर्यन्ता भवेत्, प्रपत्तिपर्यन्ता भवेत्, प्रपत्तिस्वरूपा भवेत्। स एव उपायः, अन्यः उपायो नास्ति। मया कृतेन भक्त्याद्यनुष्ठानेनापि सः प्राप्यः इति भावः न भवेत्, अन्यथा स्वीयं कर्तृत्वम् आगच्छति। स्वयम् उपायः, मदीयप्रयत्नः उपायः, मदीयं कर्म उपायः इति भवति। उपायस्तु स एव परमपुरुषः, नान्यः कोऽपि। अतः तस्यैव उपायत्व उपपादनार्थमेव अत्र भक्तिप्रपत्तिभ्यां प्रसन्नः स एव पूर्वोक्तः तत्त्वस्वरूपेण यः प्रतिपादितः श्रीमन्नारायण एव चिदचिद्विशिष्टाद्वैतं तत्त्वमिति, तादृशः चिदचिद्विशिष्टाद्वैतस्वरूपः श्रीमन्नारायणः एव उपायः। भक्तिप्रपत्तिभ्यां प्रसन्नः स
स एवोपायः। एवं स च परमपुरुषः एव अनेन जीवेन प्राप्यः अपि। कथं प्राप्यः? अहम् अपि परमपुरुषोऽस्मि इत्याकारकभावेन प्राप्यः न। तादृशं पूर्वपक्षं परैः उक्तं परिपूर्णरूपेण निरसनं कुर्वन्नेव वक्ति अप्राकृतदेशविशिष्टः सः पूर्वोक्तः श्रीमन्नारायणः एव प्राप्यः। अयञ्च देशः प्राकृतदेशः, प्रकृतिसम्बद्धः देशः। कः? लीलाविभूतिः। सः नित्यविभूतिः, परमपदम्, अक्षरं धाम, तादृशं तत् यद्वर्तते तत् अप्राकृतदेशरूपेण विद्यमानं। प्रकृतिसम्बन्धः एव नास्ति तत्। ईषदपि प्रकृतिसम्बन्धो नास्ति। प्रकृतिसम्बन्धो अस्ति चेत् तत्र प्राप्तुमपि अयं न शक्नोति। अतः प्रकृतिसम्बन्धरहितं तत् देशविशेषरूपेण विद्यमानं तत्र यः परमपुरुषः परात्परस्वरूपेण विराजमानः तादृशः सः श्रीमन्नारायणः पूर्वोक्तः एव प्राप्यः। तदेव तत्त्वं, स एवोपायः, स एव प्राप्यः। केवलमयं जीवः प्राप्ता। एषा प्राप्तिः इत्येवं रूपेण अस्ति खलु। तादृशप्राप्तेः फलमपि परमपुरुषः एव, परन्तु अप्राकृतदेशविशिष्टः नित्यविभूतिरूपेण विद्यमानः। सः नित्यविभूतिः अत्यन्तं विस्तृतः। तस्य त्रिपाद्विभूतिः इति अपरं नाम। पादत्रयम् आहत्य पादचतुष्टयं विभूतिः परमपुरुषस्य ऐश्वर्यं विभूतिर्नाम। एका विभूतिः प्राकृतविभूतिः, प्रकृतिमण्डलम्, अनन्तकोटिब्रह्माण्डादिभिः विशिष्टमिदम्। एतस्मात् परम् अत्यन्तं श्रेष्ठम् उपरि विद्यमानं तत् अप्राकृतदेशरूपेण विद्यमाना या नित्यविभूतिः वर्तते, सा नित्यविभूतिः त्रिपाद्विभूतिः। एतदपेक्षया त्रिगुणितमैश्वर्यं तत्र। एतदपेक्षया देशः अपि त्रिगुणितः। अनन्तकोटिब्रह्माण्डस्य यो देशो वर्तते तदपेक्षयापि त्रिगुणितो देशः तत्र। नाम तदीय देशविशेषस्य सीमामपि कथमपि वयं मनसा अपि चिन्तयितुं न शक्नुमः। तादृशः अयं देशविशेषः, अप्राकृतदेशः। तादृशदेशे विराजमानः सः परमपुरुषः एव अक्षरधाम्नः अधिपतिः एव अस्माभिः प्राप्यः। अप्राकृतदेशविशिष्टः स एव प्राप्यः। इति वेदान्तवाक्यैः प्रतिपादयताम् व्यासबोधायन गुहदेव भारुचि ब्रह्मनन्दि द्रविडाचार्य श्रीवराङ्कुश नाथ यामुनमुनि यतीश्वर प्रभृतीनां मतानुसारेण सः उपायः सः प्राप्यः स एव श्रीमन्नारायणः तत्त्वम् इत्यादिकं तु मया यथा कथमपि उपकल्प्य अत्र न प्रतिपाद्यते।
इति पूर्वाचार्यैः परमऋषिभिः सर्वैः अपि अयमंशः प्रोक्तः। कोऽंशः? सः तत्त्वं, स एव उपायः, स एव प्राप्यः इत्यादिकं निखिलमपि तत्त्वं विशिष्टाद्वैतसिद्धान्त अनुगुणं निखिलमपि तत्त्वं पूर्वाचार्यैः यत् भणितं तदेव प्रतिपाद्यते। कैः? अतः पूर्वाचार्याणां परम्परां स्मरति प्रतिपाद्यमानः अयं विषयः परम्परायां कियतां ऋषीणां महर्षीणाम् आचार्याणां च दिव्यसूरीणां च परम्परायाम् आगतम्। अतः तस्य महत्त्वम्। यः अनूचानः सः नः महान्, योऽनूचानः स नो महान्। यः अविच्छिन्नरूपेण अनूचानरूपेण परम्परायां समागच्छति सः नः महान्। यावती प्राचीना परम्परा यस्य विषयस्य कृते वर्तते सः विषयः प्रमुखः, मुख्यः, ग्राह्यः। अतः तन्महिमा अस्माभिः अवगन्तव्या इति कृत्वा तद्वक्ति एतेषां सर्वेषां च ऋषि आचार्य दिव्यसूरीणां च परम्परायां समागतं तत्त्वमेव तम् अनुसृत्यैव मया प्रतिपाद्यते। के? व्यासः, बोधायनः, सूत्रकारः, वृत्तिकारः, गुहदेवः, भारुचिः, ब्रह्मनन्दिः, एते मध्ये त्रयः ऋषयः। ततश्च द्रविडाचार्यः, द्राविडदेशीयः कश्चन आचार्यः, नाथमुनिः, यामुनमुनिः, ततश्च रामानुजमुनिः इति मुनित्रयम्। रामानुजमुनेः आचार्यः यामुनमुनिः, यामुनमुनेः अपि आचार्यः नाथमुनिः। यश्च नाथमुनिः भक्तेः भक्तिमार्गस्य उपासनप्रकारमेव स्वतः अनुष्ठानादिकमपि कुर्वन्नासीत्। इदानीं भक्तिमार्गस्य स्पष्टः उपासनमार्गः 32 ब्रह्मविद्या इत्येवं रूपेण लभ्यते। एतादृशानां 32 ब्रह्मविद्यानां भक्तिमार्गेण उपासनमार्गः कश्चन यः आसीत् तस्य साक्षात् उपासनादिकं कुर्वन्नासीत्। सः तदनन्तरं छिन्नः, नागतः परम्परायां। तादृशः नाथमुनिः अस्य भक्तिमार्गस्य प्रवर्तकः। आम्। एवं रूपेण एतादृशस्य भक्तिमार्गस्य परम्परायाम् आगतम् इदं तत्त्वं, तत्त्वस्य उपायः, उपायस्य प्राप्तिप्रकारः, तादृशस्य प्राप्यस्य स्थान वैभवादिकं निखिलमपि एवं रूपेण एभिः आचार्यैः मुनिभिः नाथ यामुनमुनि यतीश्वर प्रभृतीनां मतानुसारेण। तत्पूर्वं पुनः नाथमुनि, यामुनमुनि, ततश्च ततोपि पूर्वं षठकोपसूर्यादयः, ये परं द्राविड वेदरूपेण उच्यमान दिव्यप्रबन्धादिषु
तादृशः अयं भक्तिमार्गः प्रपत्तिमार्गः परिपूर्णरूपेण उपपादितः। तत्सर्वमपि साहित्यं परिपूर्णरूपेण साक्षात्कृत्य अनुसन्धाय तत्र विद्यमानमेव तत्त्वं येभिः आचार्यैः भगवत्पादैः रामानुजार्यैः श्रीभाष्यादिषु स्पष्टरूपेण उपपादितम्। तदेव अस्मत् आचार्यपरम्परापर्यन्तमपि समायाति। अतः एतेषाम् आचार्यचरणानां परम्परायाम् आगतमेव तत्त्वम्। अतः मुनि यतीश्वर प्रभृतीनां च एतेषाम् आचार्याणां गुरूणां ऋषीणां च सर्वेषां मतम् अनुसृत्य मतानुसारेण एतादृशमेव मतं मदीयं मतं नास्ति कुत्रापि तन्मतमेव अनुसृत्य तैरुक्तमेव वचनादिकम् अवलम्ब्य तैरुक्तमेव प्रतिपादनसरण्यादिकं च आश्रित्य तन्मतानुसारेण अहं केवलं तैरुक्तमेव तत्त्वं बालबोधनार्थम् उपदिशामि। ये परम् एतस्मिन् गहने शास्त्रे प्रवेष्टुमभिलषन्ति बालाः तादृशानां कृते बोधार्थम् अनायासेन ज्ञानार्थं बालानां बोधः इति चेत् अनायासेन परिज्ञानं विना प्रयासः तदवगन्तुं ते शक्नुयुः। तादृशरीत्या नाम उद्ग्रन्थेषु येभिः आचार्यचरणैः प्रतिपादितानां च अर्थतत्त्वानाम् अवगमनम् एतस्य अध्ययनेन महता सुलभेन भवितुमर्हति। सत्यं खलु पारिभाषिकानि च पदानि निखिलानि तत्त्वरूपाणि च सर्वाणि यदि समधिगतानि तदानीं तु तेषु उद्ग्रन्थेषु ते एव अर्थाः विस्तृतरूपेण प्रतिपादिताः। अतः तेषाम् अवगमने ज्ञाने अध्ययने क्लेशो न भवति। अतः बालबोधनार्थं मया प्रतिपाद्यते प्रकाश्यते। प्रतिपादनवेलायामपि वेदान्तस्य मार्गं विच्छिद्य कुत्रापि न गच्छामि। वेदान्तमनुसृत्यैव अहमेतत् सर्वं प्रतिपादयामि। अतः वक्ति वेदान्त अनुसारिणी मया प्रकाश्यते। वेदान्तमनुसृत्यैव नाम उपनिषत्सु प्रतिपादितं निखिलमपि तत्त्वम् अनुसृत्यैव पूर्वाचार्यैः यत् भाष्यादिरूपेण व्याख्यानादिरूपेण टिप्पण्यादिरूपेण प्रवचनादिरूपेण च उपपादितं तत्सर्वं परिपूर्णरूपेण आलोक्य तदनुसारमेव अहं ब्रवीमि। तदनुसाररूपेण उपपाद्यमाना एषा कीदृशी इत्येतत् तदर्थं वक्ति तत्र वेदान्तानुसारिणी एषा कीदृशी इति चेत् यतीन्द्रस्य मतप्रवेशे क्लेशः न भवेत्। मतप्रवेशे सहयोगः भवेत्। तत्तु अत्यन्तं गहनं गाढं निगूढं महता प्रयत्नेन अधिगन्तुं योग्यम्। अतः कश्चन करदीपः अपेक्षितः, प्रकाशः अपेक्षितः। अतः तादृशस्य तस्य यतीन्द्रस्य मतस्य कृते एषा दीपिका यथा भवेत् तथा मया वेदान्तानुसारिणी प्रकाश्यते। मतानुसारेण तेषां हार्दं यद्वर्तते तदनुसृत्यैव
तेषां हृदये यद्वर्तते तदनुसृत्यैव तेषां हृदयं कथम् अहं ज्ञातुं शक्नोमि इति चेत् तेषां ग्रन्थानां परिपूर्णरूपेण अध्ययनं च केषां सविधे कृतम् आचार्याणां सविधे मदाचार्याणाम् अस्मदाचार्याणां सविधे के ते महाचार्याः तेषां सर्वेषां सविधे पूर्वाचार्याणां सर्वेषाम् अपि हृद्गतं मतम् अधिगतं तदनुसारेणैव मया अत्र प्रकाश्यते प्रकाशनवेलायां सङ्ग्रहक्रमः अवलम्ब्यते सङ्गृह्य प्रतिपाद्यते यद्यपि विस्ताररूपेण तु तत्र वर्तते विस्तृतस्य तस्य अर्थतत्त्वस्य अवगमने यथा रुचिर्भवेत् सहयोगः भवेत् क्लेशः न भवेत् अनायासेन ग्रहणं भवेत् तथा कर्तुम् अयं सङ्ग्रहरूपेण मया पूर्वोक्ताः अर्थाः पूर्वाचार्यैः उक्ताः अर्थाः प्रकाश्यन्ते मया प्रतिपाद्यते इत्यपि नोक्तम् ते अर्थाः मया प्रकाश्यन्ते मया प्रकाशम् आनेतव्यं तावदेव मदीयं कर्तव्यम् अहं प्रकाशम् आनयामि सो प्रकाशे यदा आनीतं तर्हि भवन्तः एव अवगन्तुं शक्नुवन्ति अवगत्य तु अग्रे सरन्ति चेत् भवत्कृते अनायासेन शास्त्राध्ययनं पूर्णं भवति अतः यतीन्द्रमतदीपिकाख्या एतस्य प्रकरणग्रन्थस्य एकं नाम अभिधानं मया दत्तम् आख्या इति चेत् अभिधानं तस्य नामैव यतीन्द्रमतदीपिका एषः एकः लघुप्रबन्धः सरलः प्रबन्धः तस्य यतीन्द्रमतदीपिका इति नाम सा कीदृशी चेत् परिपूर्णरूपेण परिभाषा विशिष्टा परिभाषा नाम तान्त्रिकसङ्केतः तन्त्रसम्बन्धी अत्र तन्त्रं तु विशिष्टाद्वैतसिद्धान्तः एतादृशविशिष्टाद्वैतसिद्धान्तरूपतन्त्रं शास्त्रं तत्सम्बन्धि पारिभाषिकाः शब्दाः ते एव अत्र प्रतिपाद्यन्ते एते पारिभाषिकाः शब्दाः शारीरकपारिभाषिकाः शरीरस्य इदं शरीरम् इदं शरीरम् इति चेत् शारीरं जीवः जीवः अपि शरीरं परमपुरुषस्य अतः शारीरम् इति चेत् परमात्मतत्त्वम् अतः परमात्मतत्त्वसम्बन्धि परिभाषाः तान्त्रिकसङ्केताः अत्र प्रतिपाद्यन्ते अतः एतस्य अपरमपि नाम शारीरिकपरिभाषा शारीरिकपरिभाषायाः एव यतीन्द्रमतदीपिका इत्यपि नाम मया सङ्ग्रहेण प्रकाश्यते मत्कृते एतादृश बालबोध सहयोगात्मक ग्रन्थविशेषस्य प्रकाशने परिपूर्णः सहयोगः कृपाविशेषः अस्मदाचार्याणां ये परम् आचार्याः महाचार्याः इत्येवं रूपेण प्रथिताः अतः तेषां कृपाविशेषेणैव एतद्भवति इति स्वाचार्यस्य कृतज्ञतापूर्वकं वारं वारं कृतज्ञतां समर्पयन् महाचार्य परमकृपावलम्बिना मया तदीया कृपा न भवेत् चेत् मया वेदान्तादीनां रहस्यम् अधिगन्तुमेव न शक्यते स्म परमया कृपया तैः उपपादितं भणितं परिपूर्णरूपेण मत्कृते यथा बोधो भवेत् तथा प्रतिपादितं तैः प्रतिपादितं क्रममेव अनुसृत्य तत्कृपया एव मया एषः सङ्ग्रहेण प्रकाश्यते अहं प्रकाशमेवं करोमि उपपादितं निखिलमपि आचार्यैः तैरुक्तं निखिलं प्रकाशमानेतुं मदीयः अयं प्रयत्नः ज्ञायते इति अत्र सर्वप्रथमम् अस्य ग्रन्थस्य आदौ प्रतिज्ञाभागः प्रतिज्ञाग्रन्थः
एवं प्रतिज्ञां करोति अहमेवं करिष्यामि तत्र कारणभूताः इमे तत्र प्रतिपाद्यमानञ्च तत्त्वं न नूतनं पूर्णरूपेण परम्परायाम् आगतं परम्परायाम् आगतत्वादेव अस्य माहात्म्यं मया प्रतिपाद्यते इति कृत्वा तत्र माहात्म्यं नास्ति एतस्य अवगाहनेन अवगमनेनैव शास्त्रे प्रवेशः सुकरः शास्त्रम् अन्यत् किमपि न वक्ति एतदेव उपपादयति कः पुरुषार्थः किं तत्त्वं कथं कः प्राप्यः प्राप्ता कः प्राप्त्युपायाः के एतदेव खलु तत्सर्वम् एवं रूपेण मया अग्रे प्रतिपाद्यते इति प्रतिज्ञां कृत्वा अग्रे ग्रन्थम् आरभते श्रीमन्नारायण एव चिदचिद्विशिष्टाद्वैतं तत्त्वं भक्तिं प्रपत्तिभ्यां प्रसन्नस्येवोपायः अप्राकृतदेशविशिष्टस्यैव प्राप्यः इति वेदान्ताख्ये प्रतिपादयताम् ज्ञानबोधायन गुहदेव भानुचित्ब्रह्मनन्दिद्रविडाचार्य श्रीपराङ्कुशनाथयामुनीश्वरप्रभृतीनाम् मतानुसारेण बालबोधनार्थं यतीन्द्रमलदीपिकाख्या शारीरिकपरिभाषा महाचार्यकृपावलम्बिना मया यथामति संग्रहेण प्रकाश्यते।